ओम नमः शिवाय। श्री शिव महापुराणम कोटिरुद्र संहिता अथ चत्वारिंशोऽध्यायः। शिवरात्रिमाहात्म्यम्। ऋषय ऊचुः सूत ते वचनं श्रुत्वा परानन्दं वयं गता। विस्तरात् कथय प्रीत्या तदेव ब्रह्ममुत्तमं कृतं पुरा च केनेह सुतैतद्व्रतमुत्तमं कृत्वाप्यज्ञानतश्चैव प्राप्तं किं फलमुत्तमम्। सूत उवाच श्रूयतां ऋषया सर्वे कथयामि पुरातनम् इतिहासं निषादस्य सर्वपापप्रणाशनं। पुरा कश्चिद्वने भिल्लो नाम्ना ह्यासीत् गुरुध्रुवः। कुटुम्बी बलवान् क्रूरकर्मपरायणः। निरन्तरं वने गत्वा मृगान् हन्ति स्म नित्यशः। चौर्यं च विविधं तत्र करोति स्म वने वसन्। बाल्यादारभ्य तेनेह कृतं किञ्चित् शुभं नहि। महान् कालो व्यतीयाय वने तस्य दुरात्मनः। कदाचित् शिवरात्रिश्च प्राप्तासीत् तत्र शोभना। न दुरात्मा स्म जानाति महद्वननिवासकृत्। एतस्मिन् समये भिल्लो मात्रा पित्रा स्त्रिया तथा। प्रार्थितश्च क्षुधाविष्टैर्भक्षे देहि वनेचर इति सम्प्रार्थिता सोऽपि धनुरादाय सत्वरं। जगाम मृगहिंसार्थं बभ्राम सकलं वनं। दैवयोगात् तदा तेन न प्राप्तं किमिदेव हि अस्तं प्राप्तस्तदा सूर्या स वै दुःखमुपागतः। किं कर्तव्यं क्व गन्तव्यं न प्राप्तव्यं मेत्य किञ्चन। बालाश्च ये गृहे तेषां किं पित्रोश्च भविष्यति। मदीयं वै कलत्रं च तस्या किञ्चित् भविष्यति। किञ्चित् गृहीत्वा हि मया गन्तव्यं नान्यथा भवेत्। इत्थं विचार्य स व्याधो जलाशय समीपगः। जलावतरणं यत्र तत्र गत्वा स्वयं स्थितः। अवश्यमत्र कश्चिद्वै जीवश्चैवागमिष्यति। तं मत्वा सुगृहं प्रीत्या यास्यामि कृतकार्यकः। इति मत्वा स वै वृक्षमेकं बिल्वेति संज्ञकं। समारुह्य स्थितस्तत्र जलमादाय भिल्लकः। कदा यास्यति कश्चिद्वै कदा हन्यामहं पुनः। इति बुद्धिसमास्थाय स्थितोऽसौ क्षुत्तृषान्वितः। तदरात्रौ प्रथमे यामे मृगी त्वेका समागता। तृषार्ता चकिता सा च प्रोत्फालं कुर्वनी तदा। तां दृष्ट्वा च तदा तेन तद्वदार्थमथोऽवसरः। संहृष्टेन द्रुतं बाणं धनुषि स्वे हि सन्दधे। इत्येवं कुर्वतस्तस्य जलं बिल्वदलानि च पतितानि ह्यधस्तत्र शिवलिङ्गमभूत्ततः। यामस्य प्रथमस्यैव पूजा जाता शिवस्य च। तन्महिम्ना हि तस्यैव पातकं गलितं तदा। तत्रत्यं चैव तच्छब्दं श्रुत्वा सा हरिणी भिया। व्याधं दृष्ट्वा व्याकुला हि वचनं चेदमब्रवीत्। मृग्युवाच किं कर्तुमिच्छसि व्याधरूपं वद ममाग्रतः। किं कर्तुमिच्छसि व्याध सत्यं वद ममाग्रतः।
तच्छ्रुत्वा हरिणी वाक्यं व्याधो वचनमब्रवीत्। व्याध उवाच कुटुम्बं क्षुधितं मेद्य हत्वा त्वां तर्पयाम्यहं। दारुणं तद्वचा श्रुत्वा दृष्ट्वा तं दुर्धरं खलं। किं करोमि क्व गच्छामि ह्युपायं रचयाम्यहम्। इत्थं विचार्य सा तत्र वचनं चेदमब्रवीत्। मृग्युवाच मन्ममासेन सुखं ते स्याद्देहस्यानर्थकारिणः। अधिकं किं महत्पुण्यं धन्याहं नात्र संशयः। उपकारकस्यैव यत्पुण्यं जायते त्विह तत्पुण्यं शक्यते नैव वक्तुं वर्षशतैरपि। परं तु शिशवो मेद्य वर्तन्ते स्वाश्रमेऽखिला। भगिन्यै तान् समर्प्यैव प्रायास्ये स्वामिनेऽथवा। न मे मिथ्या वचस्त्वं हि विजानीहि वनेचर। आयास्वेय पुनश्चाहं समीपं तेन संशयः। स्थिता सत्येन धरणी सत्येनैव च वारिधिः। सत्येन जलधाराश्च सत्ये सर्वं प्रतिष्ठितम्। सूत उवाच इत्युक्तोऽपि तथा व्याधो न मेने तद्वचो तदा। इत्युक्तोऽपि तया व्याधो न मेने तद्वचो यदा। तदा सुविस्मिता भीता वचनं सा ब्रवीत् पुनः। मृग्युवाच शृणु व्याध प्रवक्ष्यामि शपथं हि करोम्यहम्। आगच्छेयं यथा तेन समीपं स्वगृहात् गता। ब्राह्मणो वेदविक्रेता सन्ध्याहीनस्त्रिकालकम्। स्त्रिया स्वस्वामिनो याज्ञां समुल्लङ्घ्य क्रियान्विताः। कृतघ्ने चैव यत्पापं विमुखे हरे। द्रोहिणश्चैव यत्पापं धर्मलङ्घने। विश्वासघातके यच्च तथा वै छलकर्तरि। तेन पापेन लिम्पामि यद्यहं नागमे पुनः। इत्याद्यनेकशपथः मृगी कृत्वा स्थिता यदा। तदा व्याधा स विश्वस्य गच्छेति गृहमब्रवीत्। मृगी दृष्टा जलं पीत्वा गता स्वाश्रममण्डलं। तावच्च प्रथमो यामस्तस्य निद्रां विना गतः। तदीया भगिनी या वै मृगी च परिभाविता। तस्या मार्गं विचिन्वन्ती या जगाम जलार्थिनी। तां दृष्ट्वा च स्वयं बिल्लोकार्श्रोद्बाणस्य कर्षणं। पूर्वज्जलपत्राणि पतितानि शिवोपरि। यामस्य च द्वितीयस्य तेन शम्भोर्महात्मनः। पूजा जाता प्रसङ्गेन व्याधस्य सुखदायिनी। मृगी सा प्राह तं दृष्ट्वा किं करोषि वनेचर। पूर्ववत्कथितं तेन तच्छ्रुत्वाह मृगी पुनः। धन्याहं ब्रूयतां व्याध सफलं देहधारणम्। अनित्येन शरीरेण उपकारो भविष्यति। परन्तु मम बालाश्च गृहे तिष्ठन्ति चार्भका। भर्ते तांश्च समर्प्यैव ह्यागमिष्याम्यहं पुनः। व्याध उवाच त्वया चोक्तं न मन्येऽहं हन्मि त्वां नात्र संशयः। तच्छ्रुत्वा हरिणी प्राह शपथं कुर्वती हरे। मृग्युवाच शृणु व्याध प्रवक्ष्यामि नागच्छेयं पुनर्यदि। वाचा विचलितो यस्तो सुकृतं तेन हारितं। परिणीतां स्त्रियं हित्वा गच्छन्त्यन्यां च या पुमान्।
स्वमुल्लङ्घ्य कल्पितेन च यो व्रजेत् विष्णुभक्तिसमायुक्ता शिवनिन्दां करोति यः पितृक्षयाः मासाद्य शून्यं चैवाक्रमेदिह कृत्वा च परितापं हि करोति वचनं पुनः तेन पापेन लिम्पामि नागच्छेयं पुनर्यदि। सूत उवाच इत्युक्तश्च तया व्याधो गच्छेत्यामृगीं च सः सा मृगी च जलं पीत्वा दृष्ट्वा गच्छस्वमाश्रमम्। तावद्द्वितीयो यामो वै तस्य निद्रां विना गतः एतस्मिन् समये तत्र प्राप्ते यामे तृतीयके ज्ञात्वा विलम्बं तदन्वेषणतत्परः तद्यामे मृगदार्क्षजलमार्गगतं ततः पुष्टं मृगं च तं दृष्ट्वा हृष्टो वनचरः स वै शरं धनुषि सन्धाय हन्तुं तं हि प्रचक्रमे तदैवं पूर्वतस्तस्य बिल्वपत्राणि कानिचित् तत्प्रारब्धवशाद् विष्णो पतितानि शिवोपरि तेन तृतीययामस्य तद्रात्रौ तस्य भाग्यतः पूजा जाता शिवस्यैव कृपालुत्वं प्रदर्शितं श्रुत्वा तत्र च तं शब्दं किं करोषीति प्राहसः कुटुम्बार्थमहं हन्मि त्वां व्याधश्चेति सोऽब्रवीत् तच्छ्रुत्वा व्याधवचनं हरिणो हृष्टमानसः द्रुतमेव च तं व्याधं वचनं चेदमब्रवीत् हरिण उवाच धन्योऽहं पुष्टिमानद्य भवत्तृप्तिर्भविष्यति यम्याङ्गं नोपकारार्थं तस्य सर्वं वृथा गतं यो वै सामर्थ्ययुक्तश्च नोपकारं करोति वै तत्सामर्थ्य भवेद्व्यर्थं परत्र नरकं व्रजेत् परन्तु बालकान् स्वांश्च समर्प्य जननीन् शिशून् आश्वास्याप्यथ तान् सर्वानागमिष्याम्यहं पुनः इत्युक्तस्तेन स व्याधो विस्मितोऽतीव चेतसि मनाक्शुद्धमना नष्टपापपुञ्जो वचो ब्रवीत् व्याध उवाच ये ये समागताश्चात्र ते सर्वे त्वया यथा कथयित्वा गता ह्यत्र नायान्त्यद्यापि बन्धका त्वं चापि सङ्कटे प्राप्तो व्यलीकं च गमिष्यसि मम सञ्जीवनं चाद्य भविष्यति कथं मृग उवाच शृणु व्याध प्रवक्ष्यामि नानृतं विद्यते मयि सत्येन सर्वं ब्रह्माण्डं तिष्ठत्येव चराचरं यस्य वाणी व्यलीका हि तत्पुण्यं गलितं क्षणात् तथापि शृणु वै सत्या प्रतिज्ञां मम भिल्लक सन्ध्यायां मैथुने घस्ने शिवरात्र्यां च भोजने कूटसाक्षे न्यासहारे सन्ध्यायिने द्विजे तथा शिवहीनं मुखं यस्य नोपकर्ता क्षमोऽपि सन् पर्वणि श्रीफलस्यैव त्रूटने भक्ष्यभक्षणे असम्पूज्य शिवं भस्मरहितश्चान्नभुक् च यः
एतेषां पातकं मे स्यान्नागच्छेयं पुनर्यदि। सूत उवाच इति श्रुत्वा वचस्तस्य गच्छ शीघ्रं समाव्रज। स व्याधेनैव मुक्तस्तो जलं पीत्वा गतो मृगः। ते सर्वे मिलितास्तत्र स्वाश्रमे कृतसुप्रणा। वृत्तान्तं चैव तं सर्वं श्रुत्वा सम्यक् परस्परं। गन्तव्यं निश्चयेनेति सत्यपाशेन यन्त्रिता। आश्वास्य बालकांस्तत्र गन्तुमुत्कण्ठितास्तदा। मृगी ज्येष्ठा च या तत्र स्वामिनं वाक्यमब्रवीत्। त्वां विना बालका ह्यत्र कथं स्थास्यन्ति वै मृगा। प्रथमं तु मया तत्र प्रतिज्ञा च कृता प्रभो। तस्मान्मया च गन्तव्यं भवद्भ्यां स्थीयतामिह। इति तद्वचनं श्रुत्वा कनिष्ठा वाक्यमब्रवीत्। अहं त्वत्सेविका चाद्य गच्छामि स्थीयतां त्वया। तच्छ्रुत्वा च मृगा प्राह गम्यते तत्र वै मया। भवत्यौ तिष्ठतां चात्र मातृता शिशुरक्षणम्। तत्स्वामी वचनं श्रुत्वा मेनाते तन्न धर्मतः। प्रोचु प्रीत्या सुभर्तारं वैधव्ये जीवितं च धिक्। बालानाश्वास्य तांस्तत्र समर्प्य सहवासिनः। गतास्ते सर्व एवासु यवास्ते व्याधसत्तमः। ते बाला अपि सर्वं वै विलोक्यानुसमागता। एतेषां या गते स्वार्धं ह्यस्माक सा भवत्तिते। तान् दृष्ट्वा हर्षितो व्याधो बाणं धनुषि सन्दधे। पुनश्च जलपत्राणि पतितानि शिवोपरि। तेन जाता चतुर्थ्यस्य पूजायामस्य वै शुभा। तस्य पाप तदा सर्वभस्मसात् अभवत् क्षणात्। मृगश्चूचुः शीघ्रं वै व्याधसत्तमा। अस्माकं सार्थकं देहं कुरु त्वं हि कृपां कुरु। सूत उवाच इति तेषां वचः श्रुत्वा व्याधो विस्मयमागतः। शिवपूजाप्रभावेण ज्ञानं दुर्लभमाप्तवान्। एते धन्या मृगाश्चैव ज्ञानहीना सुसम्मता। स्वीयेनैव शरीरेण परोपकरणे रता। मानुष्यं जन्म सम्प्राप्य साधितं किं मयाधुना। परकीयं च सम्पीड्य शरीरं पोषितं मया। कुटुम्बपोषितं नित्यं कृत्वा पापान्यनेकशः। एवं पापानि हा कृत्वा का गतिर्मे भविष्यति। कां वा गमिष्यामि पातकं जन्मतः कृतम्। इदानीं चिन्तयाम्येवं धिक् च जीवनं मम। इति ज्ञानं समापन्नो बाणं संवारयस्तदा। गम्यतां च मृगश्रेष्ठा धन्यास्त इति चाब्रवीत्। इत्युक्ते च तदा तेन प्रसन्ना शङ्करस्तदा। पूजितं च स्वरूपं हि दर्शयामास सम्मतम्। संस्पृश्य कृपया शम्भुस्तं व्याधं प्रीतितो ब्रवीत्। वरं ब्रूहि प्रसन्नोऽस्मि व्रतेनानेन भिल्लक। व्याधोऽपि शिवरूपं च दृष्ट्वा मुक्तो भवक्षणात्। पपात शिवपादाग्रे सर्वं प्राप्तमिति ब्रुवन्। शिवोऽपि सुप्रसन्नात्मा नाम दत्त्वा गुहेति च। विलोक्य तं कृपादृष्ट्या तस्मै दिव्यान् वरानदात्। शिव उवाच शृणु व्याधाद्य भोगास्त्वं
भुक्षदिव्यान्यथेप्सितान् राजधानीं सभा समाश्रित्य शृङ्गवीरपुरे पराम् अनपाया वंशवृद्धिश्लाघनीया सुरैरपि गृहे रामस्तव व्याधः समायास्यति निश्चितं करिष्यति त्वया मैत्री मद्भक्तः सहकारकः मत्सेवासक्तचेतास्त्वं मुक्तिं यास्यसि दुर्लभाम्। सूत उवाच एतस्मिन्नन्तरे ते तु कृत्वा शङ्करदर्शनं सर्वं प्रणम्य सन्मुक्तिमृगयोने प्रपेदिरे विमानं च समारुह्य दिव्यदेहागतास्तदा शिवदर्शनमात्रेण सापमुक्ता दिवं गता व्याधेश्वरा शिवो जाता पर्वते हर्बुदाचले दर्शनात् पूजनात् सद्यो भुक्तिमुक्तिप्रदायकः। व्याधोऽपि तद्दिनान्नूनं भोगान् च सुरसत्तमा भुक्त्वा रामकृपां प्राप्य शिवसायुज्यमाप्तवान् अज्ञानात् स व्रतञ्चैतत् कृत्वा सायुज्यमाप्तवान् किं पुनर्भक्ति रूपन्ना यान्ति तन्मयतां शुभां विचार्यं सर्वशास्त्राणि धर्माश्चैवाप्यनेकशः शिवरात्रिव्रतमिदं सर्वोत्कृष्टं प्रकीर्तितं व्रतानि विविधान्यत्र तीर्थानि विविधानि च दानानि च विचित्राणि मखाश्च विविधास्तथा तपांसि विविधान्येव जपाश्चैवाप्यनेकशः नैतेन समता यान्ति शिवरात्रिव्रतेन च तस्माच्छुभतरं चैतत् कर्तव्यं हितमीप्सुभिः शिवरात्रिव्रतं दिव्यं भुक्तिमुक्तिप्रदं सदा एतत् सर्वं समाख्यातं शिवरात्रिव्रतं शुभं व्रतराजेति विख्यातं किमन्यत् श्रोतुमिच्छसि इति श्रीशिवमहापुराणे चतुर्थ्यां कोटिरुद्रसंहितायां व्याधेश्वरमाहात्म्ये शिवरात्रिव्रतमाहात्म्यवर्णनं नाम 40:ओऽध्यायः। अथैकचत्वारिंशोऽध्यायः। मुक्तिनिरूपणं ऋषय ऊचुः मुक्तिर्नाम तया प्रोक्ता तस्या किं नु भवेदिह अवस्था कीदृशी तत्र भवेदिति वदस्व नः। सूत उवाच मुक्तिश्चतुर्विधा प्रोक्ता श्रूयतां कथयामि वः संसारक्लेशसङ्घन्त्रीं परमानन्ददायिनी सारूप्या चैव सालोक्या सानिध्या च तया तथा परा सायुज्या च चतुर्थी सा व्रते नानेन या भवेत्। मुक्तिर्दाता मुनिश्रेष्ठा केवलं शिव उच्यते ब्रह्माद्या नैते गेया केवलं च त्रिवर्गदा ब्रह्माद्या त्रिगुणाधीशा शिवस्त्रिगुणतः परः निर्विकारी परब्रह्म तुर्या प्रकृतितः परः ज्ञानरूपोऽव्यया साक्षी ज्ञानगम्योऽद्वया स्वयं कैवल्यमुक्तिदासोऽत्र त्रिवर्गस्य प्रदोपिः कैवल्याख्या पंचमी च दुर्लभा सर्वथा नृणां तल्लक्षणं प्रवक्ष्यामि श्रूयतामृषिसत्तमा उत्पद्यते यथा सर्व येनैतत्पाल्यते जगत् यस्मिश्च लीयते तद्धि येन सर्वमिदं ततं तदेव शिवरूपं हि पठ्यते च मुनीश्वरा सकलं निष्फलं चेति द्विविधं वेदवर्णितं विष्णुना तच्च न ज्ञातं ब्रह्मणा न च तत्तथा कुमाराद्यैश्च न ज्ञातं नारदेन वै शुकेन व्यासपुत्रेण व्यासेन च मुनीश्वरै तत्पूर्वश्चाखिलैर्देवैर्वेदैः शास्त्रैः तथा नहि सत्यं ज्ञानमनृतं
सत्यं ज्ञानमनन्तं च सच्चिदानन्दसंगितं निर्गुणो निरुपाधिश्चाव्यया शुद्धो निरञ्जनः न रक्तो नैव पीतश्च न श्वेते नील एव च न ह्रस्वो न च दीर्घश्च न स्थूला सूक्ष्म एव च यतो वाचो निवर्तन्ते अप्राप्य मनसा सह तदेव परमं प्रोक्तं ब्रह्मैव शिवसंज्ञकम् आकाशं व्यापकं यद्वत् तथैव व्यापकं त्विदं मायातीतं परात्मानं द्वन्द्वातीतं विमत्सरं तत्प्राप्तिश्च भवेदत्र शिवज्ञानोदयाद्ध्रुवम् भजनाद्वा शिवस्यैव सूक्ष्ममत्या सतां द्विजा ज्ञानं तु दुष्करं लोके भजनं सुकरं मतं तस्मात् शिवं च भजत मुक्त्यर्थमपि सत्तमा शिवो हि भजनाधीनो ज्ञानात्मा मोक्षदा परः भक्त्यैव बहवः सिद्धा मुक्तिं प्रापो परां मुदा ज्ञानमाता शम्भुभक्तिर्मुक्तिभुक्तिप्रदा सदा सुलभा यत्प्रसादाद्धि सत्प्रेमाङ्कुरलक्षणा सा भक्तिर्विविधा ज्ञेया सगुणा निर्गुणा द्विजा वैधि स्वाभाविकी या वरा सा स्मृता परा नैष्ठिक्यनैष्ठिकी भेदात् द्विविधैव हि कीर्तिता षड्विधा नैष्ठिकी ज्ञेया द्वितीयैकविधा स्मृता विहिता विहिता भेदात्तामनेकां विदुर्बुधा तयोर्बहुविधत्वाच्च विस्तारो नहि वर्ण्यते तेन वाङ्गे उभे ज्ञेये श्रवणादिकभेदतः सुदुष्करे तत्प्रसादं विना च सुकरे ततः भक्तिज्ञानेन भिन्ने हि शम्भुना वर्णिते द्विजा तस्माद्भेदो न कर्तव्यस्तत्कर्तो सर्वदा सुखं विज्ञानं न भवत्येव द्विजा भक्तिविरोधिनः शम्भुभक्तिकरस्यैव भवेज्ज्ञानोदयो धृतं तस्माद्भक्तिर्महेशस्य साधनीया मुनीश्वरा तथैव निखिलं सिद्धं भविष्यति न संशयः इति पृष्टं भवद्भिर्यत्तदेव कथितमया तच्छ्रुत्वा सर्वपापेभ्यो मुच्यते नात्र संशयः इति श्रीशिवमहापुराणे चतुर्थ्यां कोटिरुद्रसंहितां मुक्तिनिरूपणं नामैकचत्वारिंशोऽध्यायः। ॐ नमः शिवाय।